गजाननान् विद्यारम्भे वाये च प्रवेशे निग्रमे तदा शुक्लाम्बरधरं देवं शिशुवर्णं चतुर्भुजम् अभिसिद्ध्या सिद्ध्यार्थं भुजतो यासुरासुरैः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके सर्वदा सर्वकार्येषु नास्तेषां मङ्गलम् तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव लाभास्तेषां जयस्तेषां कुतस्तेषां पराजयः यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः नन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते सुरे सकलकल्याणं भाजनं यत्र जायते सर्वेश्वरमकार्येषु त्रयस्ते भुवनेश्वरात् विनायकं गुरुं भानुं ब्रह्मा विष्णु महेश्वरात् सर्वकार्यशुद्धे वन्दे काशिवा गंगा भवानी मणिकर्णिकां निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा मंगलकारी श्रुता सिद्धि बुद्धि श्रीमन्महा गणाधिपते।